ഓം നമോ ഭഗവതേ വാസുദേവായ. ശ്രീമദ്ഭാഗവതം പ്രഥമസ്കന്ധഃ അഥ ത്രയോദശോऽധ്യായः. സൂത ഉവാച. വിദുരസ്തീർത്ഥയാത്രായാം മൈത്രേയാദാത്മനോ ഗതിം ജ്ഞാത്വാ ഗാഥാസ്തിനപുരം തയാ വാപ്തവിവിത്സിതഃ. യാവതഃ കൃതവാൻ പ്രശ്നാൻ क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः. तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वदपृथा. गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर् ज्ञातयः ससुता स्त्रियः. प्रत्युज्जग्मुप्रहर्षेण प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः. मुमुचु प्रेम भाष्पौखं विरहौत्कण्ठ्यकातराः. राजा तमर्हयाश्चक्रे कृतासन परिग्रहं तं भुक्तवन्तं विश्रान्तं आसीनं सुखमासने. प्रश्रयावनतो राजा प्राह तेषां च शृण्वतां. युधिष्ठिर उवाच. अपि स्मरधनो युष्मत् पक्षच्छाया समेधितान् विपद्गणाद्विषाज्ञाधेर्मोचिता यत् समाकृताः. कया वृत्त्या वर्तिदं वश्च अभीक्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानिह भूतले. भवद्विदा भागवतास्तीर्थभूता स्वयं विभो तीर्थिकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता. अभिन्न सुहृदस्तात बान्धवा कृष्णदेवताः दृष्टा श्रुता वा यदवः स्वपुर्यां सुखमासते. इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयम्. नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयेत् स करुणो दुःखितान् द्रष्टुमक्षमः. कञ्चित् कालमधावास्तीत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयसकृत् सर्वेषां प्रीतिमावहन्. अभिभ्रतरम्या दण्डं यथावदकारिषु यावदद्धारशूद्रत्वं शापाद्वर्षशतं यमः. युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रियाम्. एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः. विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत. राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम्. प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् काल सर्वेषां नः समागतः. येन चैवाभिपन्योऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः. पितृभ्रातृः सुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे. अहो महीयसी जान्दोर्जीविताशायया भवान् भीमापवर्जितं पिण्डम् आदते गृहपालवत्. अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः. कृतं क्षेत्रं धनं येषां तद्दत्तैरसुरभिक्रियत्. तस्यावित्तव देहोऽयं कृपणस्य जिजीविषोः पर्यैत्यनिश्चतो जीर्णो जरया वाससि इव. गतस्वार्थम् इमं देहं विरक्तो मुक्तबन्धनः. अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः. यस्वकात् परतो वेह
जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजत्स नरोत्तमः अधोदीचिं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोऽर्कवाक्पायशः कालपुंसां गुणविकर्षणः एवं राजा विदूरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीडः चित्वा स्वेषु स्नेहपाशान् दृढिन्नो निश्चक्राम भ्रातृसन्दर्शिताद्वां पदिं प्रयान्तं सुबलस्य पुत्रीं पतिव्रता चानुजगाम साध्वीं हिमालयं न्यस्तदण्डप्रहर्षं मन्नस्विन्नामिव सत्सभाहरः अजातशत्रुकृतमैत्रो हुताग्निर्विप्रानत्वातिलगो भूमिरुक्ममैः गृहं प्रविष्टो गुरुवन्दनाय न चाप्यशत्पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्ममानसः गावल्गणे क्व नास्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्था पितृव्यक्वगतः सुकृत् अपि मय्यकृतप्रज्ञे हतबन्धुः स भार्यया अशंसमानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरदे पाण्डो सर्वानः सुहृदः शिशून् अरक्षदां व्यसनतः पितृव्यौ क्वगतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मनाम् अजातशत्रुं प्रत्यूचे प्रभोपादावनुस्मरन् सञ्जय उवाच नाहं वेद व्यवसितं पित्रोर्वकुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अधा जगाम भगवान् नारदः सकतुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुज्योऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेद गतिं पित्रोर्भगवन् क्व गदावितः अम्बा वा कतपुत्रार्थ क्व गतावत्तपस्विनीं कर्णधार इवापारे भगवान् पारदर्शकः अधा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकात् सपालायस्ये मे वहन्ति बलिमीशितुः संयुनक्ति भूतानि स एव वियुनक्तिच्छः यथा गावो नसि प्रोता तन्द्यां बन्धा स्वदामभिः वाक्तन्द्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोग विगमाविह इच्छया क्रीडितुस्यातां तथैवेशेच्छया नृणां यन्मन्यस्ये ध्रुवं लोक अध्रुवं वाचचोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथा कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि च दुष्पदां फल्गुनी तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन्नेक आत्मानात्मानां स्वदृक् अन्दरोन्दनन्दरो भाति पश्यदं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अस्यामभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयम् अवेदक्ष्वं भवेद्यावदि महेश्वरः धृतराष्ट्रे सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रमं गतः स्रोतोभिसप्तभिर्या वै स्वर्धूनि सप्तदा व्यदात् सप्तानां पृतये नाना सप्तस्रोत प्रचक्षते
स्नात्वानुसवनं तस्मिन् हुत्वा चाग्निं यथा विधिम् अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः प्रत्याकृतचडित्रियः हरिभावनया ध्वस्त रजः सत्त्वदमाममोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे खडाबरविबाबरे ध्वस्तमाया गुणोधर्को निरुद्धः करणाशयः निवर्तिदाखिलाहार आस्ते स्थाणुविरिवाचलः तस्यान्तरायो मयि भावो संन्यस्ताखिलकर्मणः स वा आद्यादनाद्राजन् परदः पञ्चमेहनीं कळेबरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युपत्नी सहोडजे बहिस्थिता पदिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्धातीर्थनिषेवकः इत्युक्त्वा धाहुरुहत्सर्गं नारदः सहतुं बुभुरुः युधिष्ठिरो वजस्तस्य हृदि कृत्वा जहाचुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।